देव वंदिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा निःशेषजाड्यापहा। यो अन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्य अखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणस्त्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। यदा तदा यथा तथा तथैव कृष्णसत्कथा मया सदैव गीयतां तथा कृपा विधीयताम्। हरे कृष्णा। तो शब्द रूपाणी, शब्द रूपस देवः देवौ देवाः देवं देवौ देवान् देवेन देवाभ्यां देवैः देवैः देवाय देवाभ्यां देवेभ्यः देवात् देवाभ्यां देवेभ्यः देवस्य देवयोः देवानां देवे देवयोः देवेषु हे देव हे देवौ हे देवाः। एवमेव स्वर्ग नाक त्रिदीव त्रिदशालय राम कृष्ण आदित्य केशव माधव इत्यादीनाम् अकारान्तानां पुल्लिङ्गानां शब्दानामपि रूपाणि भवन्ति। इकारान्तः पुल्लिङ्गः हरिः शब्दः हरिः हरी हरयः हरिं हरी हरीन् हरिणा हरिभ्यां हरिभिः हरये हरिभ्यां हरिभ्यः हरेः हरिभ्यां हरिभ्यः हरेः हरयोः हरीणां हरौ हरयोः हरीषु हे हरे हे हरि हे हरयः। एवमेव भूपति अग्नि अतिथि ऋषि कवि पाणिनि विधि इत्यादीनाम् ईकारान्तानां पुल्लिङ्गानां शब्दानामपि रूपाणि भवन्ति। ईकारान्तः पुल्लिङ्गः पति शब्दः पतिः पती पतयः पतिं पती पतीन् पत्या पतिभ्यां पतिभिः पत्ये पतिभ्यां पतिभ्यः पत्युः पतिभ्यां पतिभ्यः पत्युः पत्योः पतीनां पत्यो पत्योः पतिषु हे पते हे पती हे पतयः। ऊकारान्तः पुल्लिङ्गः गुरु शब्दः गुरुः गुरू गुरवः गुरुं गुरु गुरून् गुरुणा गुरुभ्यां गुरुभिः गुरवे गुरुभ्यां गुरुभ्यः गुरोः गुरुभ्यां गुरुभ्यः गुरोः गुर्वोः गुरूणां गुरौ गुर्वोः गुरुषु हे गुरो हे गुरु हे गुरवः। एवमेव ऋतु धातु पशु भानु वायु शत्रु शिशु साधु इत्यादीनाम् उकारान्तानां पुल्लिङ्गानां शब्दानामपि रूपाणि भवन्ति। ऋकारान्तः पुल्लिङ्गः पितृशब्दः पिता पितरो पितरः पितरं पितरो पितॄन् पित्रा पितृभ्यां पितृभिः पित्रे पितृभ्यां पितृभ्यः पितुः पितृभ्यां पितृभ्यः पितुः पित्रोः पितॄणां पितरि पित्रोः पितृषु हे पितः हे पितरौ हे पितरः। एवमेव भ्रातृ जामातृ देव्री नृ मातृ दुहितृ यात्री ननान्द्री इत्यादीनां ऋकारान्तानां शब्दानां रूपाणि भवन्ति। अत्र प्रदत्ताः मातृ दुहितृ यातृ ननान्द्रु इति चत्वारः शब्दाः ऋकारान्ताः स्त्रीलिङ्गाः सन्ति।
अतः एतेषां चतुर्णामपि शब्दानां द्वितीय बहुवचनस्य अन्ते नकारः न भवति, तत्र विसर्गः भवति इति अवधेयम्। ऋकारान्तः पुल्लिङ्गः कर्तृ शब्दः, कर्ता, कर्तारौ, कर्तारः, कर्तारं, कर्तारौ, कर्तॄन्, कर्त्रा, कर्तृभ्यां, कर्तृभिः, कर्त्रे, कर्तृभ्यां, कर्तृभ्यः, कर्तुः, कर्तृभ्यां, कर्तृभ्यः, कर्तुः, कर्त्रोः, कर्तॄणां, कर्तरि, कर्त्रोः, कर्तृषु, हे कर्तः, हे कर्तारौ, हे कर्तारः। एवमेव धातृ, अध्येतृ, प्रष्ठृ, वक्तृ, श्रोतृ इत्यादीनां ऋकारान्तानां पुल्लिङ्गानां शब्दानामपि रूपाणि भवन्ति। उकारान्तः पुल्लिङ्गः आत्मभू शब्दः, आत्मभू, आत्मभुः, आत्मभुवौ, आत्मभुवः, आत्मभुवम्, आत्मभुवौ, आत्मभुवः, आत्मभुवा, आत्मभूभ्याम्, आत्मभूभिः, आत्मभुवे, आत्मभूभ्याम्, आत्मभूभ्यः, आत्मभुवः, आत्मभूभ्याम्, आत्मभूभ्यः, आत्मभुवः, आत्मभुवोः, आत्मभुवाम्, आत्मभुवि, आत्मभुवोः, आत्मभूषु, हे आत्मभुः, हे आत्मभुवौ, हे आत्मभुवः। एवमेव स्वभू, स्वयंभू इत्यादीनाम् उकारान्तानां पुल्लिङ्गानां शब्दानामपि रूपाणि भवन्ति। ओकारान्तः पुल्लिङ्गः गो शब्दः, गौः, गावौ, गावः, गां, गावौ, गः, गव, गोभ्यां, गोभिः, गवे, गोभ्यां, गोभ्यः, गौः, गोभ्यां, गोभ्यः, गोः, गवोः, गवां, गवी, गवोः, गोषु, हे गौः, हे गावौ, हे गावः। एवमेव उकारान्तस्य स्त्रीलिङ्गस्य द्यो शब्दस्यापि रूपाणि भवन्ति। नकारान्तः पुल्लिङ्गः महिमन् शब्दः, महिमा, महिमानौ, महिमानः, महिमानं, महिमानौ, महिम्नः, महिम्ना, महिमभ्यां, महिमभिः, महिम्ने, महिमभ्यां, महिमभ्यः, महिम्नः, महिमभ्यां, महिमभ्यः, महिम्नः, महिम्नोः, महिम्नां, महिम्नि, महिमनि, महिम्नोः, महिमसु, हे महिमन्, हे महिमानौ, हे महिमानः। एवमेव अणिमन्, गरिमन्, लघिमन्, प्रेमन्, भूमन्, मूर्धन् इत्यादीनां नकारान्तानां पुल्लिङ्गानां शब्दानामपि रूपाणि भवन्ति। नकारान्तः पुल्लिङ्गः राजन् शब्दः, राजा, राजानौ, राजानः, राजानं, राजानौ, राज्ञः, राज्ञा, राजभ्यां, राजभिः, राज्ञे, राजभ्यां, राजभ्यः, राज्ञः, राजभ्यां, राजभ्यः, राज्ञः, राज्ञोः, राज्ञां, राज्ञी, राजनी, राज्ञोः, राजसु, हे राजन्, हे राजानौ, हे राजानः। नकारान्तः पुल्लिङ्गः ब्रह्मन् शब्दः, ब्रह्मा, ब्रह्माणौ, ब्रह्माणं, ब्रह्माणः, ब्रह्माणं, ब्रह्माणौ, ब्रह्मणः, ब्रह्मणा, ब्रह्माभ्यां, ब्रह्मभिः, ब्रह्मणे, ब्रह्मभ्यां, ब्रह्मभ्यः, ब्रह्मणः, ब्रह्मभ्यां, ब्रह्मभ्यः, ब्रह्मणः, ब्रह्मणोः, ब्रह्मणां, ब्रह्मणि, ब्रह्मणोः, ब्रह्मसु, हे ब्रह्मन्, हे ब्रह्माणौ, हे ब्रह्माणः। एवमेव आत्मन्,
पुष्पधन्वन् सुधर्मन् सुपर्वन् मातरिश्वन् अग्रजन्मन् शतधन्वन् अध्वन् इत्यादीनां नकारान्तानां पुल्लिङ्गानां शब्दानामपि रूपाणि भवन्ति। इन्नन्तः पुल्लिङ्गः गुणिन् शब्दः। गुणी गुणिनौ गुणिनः गुणिनं गुणिनौ गुणिनः गुणिना गुणिभ्यां गुणिभिः गुणिने गुणिभ्यां गुणिभ्यः गुणिनः गुणिभ्यां गुणिभ्यः गुणिनः गुणिनोः गुणिनां गुणिनी गुणिनोः गुणिषु हे गुणिन् हे गुणिनौ हे गुणिनः। एवमेव ज्ञानिन् तपस्विन् त्यागिन् धनिन् मंत्रिन् रोगिन् लोभिन् इत्यादीनां इन्नन्तानां पुल्लिङ्गानां शब्दानामपि रूपाणि भवन्ति। सकारान्तः पुल्लिङ्गः विद्वस् शब्दः। विद्वान् विद्वांसौ विद्वांसः विद्वांसं विद्वांसौ विदुषः विदुषा विद्वद्भ्यां विद्वद्भिः विदुषे विद्वद्भ्यां विद्वद्भ्यः विदुषः विद्वद्भ्यां विद्वद्भ्यः विदुषः विदुषोः विदुषां विदुषी विदुषोः विद्वत्सु हे विद्वन् हे विद्वांसौ हे विद्वांसः। सकारान्तः पुल्लिङ्गः चन्द्रमस् शब्दः। चन्द्रमाः चन्द्रमसौ चन्द्रमसः चन्द्रमसं चन्द्रमसौ चन्द्रमसः चन्द्रमसा चन्द्रमोभ्यां चन्द्रमोभिः चन्द्रमसे चन्द्रमोभ्यां चन्द्रमोभ्यः चन्द्रमसः चन्द्रमोभ्यां चन्द्रमोभ्यः चन्द्रमसः चन्द्रमसोः चन्द्रमसां चन्द्रमसी चन्द्रमसोः चन्द्रमस्सु हे चन्द्रमः हे चन्द्रमसौ हे चन्द्रमसः। एवमेव अनेहस् वेधस् दिवौकस् सुमनस् प्रचेतस् सुमेधस् अमृतान्धस् इत्यादीनां सकारान्तानां पुल्लिङ्गानां शब्दानामपि रूपाणि भवन्ति। Now you guys read. अकारांत स्त्रीलिंग राम शब्दः। राम रामे रामः रामं रामे रामः राम या रामभियं रामभिः रामये रामभियं रामभियः रामयः रामभियं रामभियः रामयः रामयोः रामनाम रामयं रामयोः रामसु हे रामे हे रामे हे रामः हे रमे हे रमे हे रमा। Yes, Prabhu. It's not Rame. This things you have to see very carefully. So Ramayaha षष्ठी विभक्ति रमायाः रमयोः रमाणां सप्तमी विभक्ति रमायां रमयोः रमासु संबोधन रमे हे रमाः। Go ahead. Yes, Prabhu. Karanta स्त्रीलिंग मति शब्दः। मति मति मतायः मतिं मति मतिः मत्या मतिभ्यं मतिभिः मत्ये मताये मतिभ्यं मतिभ्यः मत्यः मत्येः
मतिभ्याम मतिभ्यः मत्यः मत्यः मत्योः मतीनां मत्यम मतौ मत्योः मतीषु हे मते हे मती हे मतायः उकरंत श्रीलिंग धेनु शब्दः धेनुः धेनु धेनवः धेनुम धेनु धेनुः वा धेनुभ्याम धेनुभिः धेन्वै धेनवे धेनुभ्याम धेनुभ्यः धेन्वः धेनुः धेनुभ्याम धेनुभ्यः धेन्वः धेनुः धेन्वोः धेनूनां धेन्वम् धेनौ धेन्वोः धेनूषु हे धेनुः धेनो हे धेनु हे धेनवः नदी शब्दः नदी नद्यौ नद्यः नदीम नद्यौ नदीः नद्या नदीभ्याम नदीभिः नद्यौ यै sorry प्रभु नद्यै नदीभ्याम नदीभ्यः नद्यः नदीभ्याम नदीभ्यः नद्यः नद्योः नदीनां नद्यम् नद्योः नदीषु हे नदी हे नद्यो हे नद्यः श्री शब्दः श्री श्रियौ श्रियः श्रियं श्रीन् श्रियौ श्रियः श्रीः श्रिया श्रीभ्यां श्रीभिः श्रियै श्रीभ्यां श्रीभ्यः श्रियः श्रीभ्यां श्रीभ्यः श्रियः श्रियोः श्रीणां श्रियं श्रियोः श्रीषु हे श्री हे श्रियौ हे श्रियः श्री शब्दः श्रीः श्रियौ श्रियः श्रियं श्रियौ श्रियः श्रिया श्रीभ्यां श्रीभिः श्रियै श्रीः श्रियं श्रीभ्यः श्रियः श्रियः श्रिया श्रीभ्यां श्रीभ्यः श्रियः श्रिया श्रियोः श्रीणां श्रियं श्रियं श्रिये श्रियोः श्रीषु हे श्रीः
हे श्रियौ हे श्रियः करन्त नपुंसक कलिंग फल फल शब्दः फलम फले फलानि फलम फले फलानि फलेन फलाभ्याम फलैः फलाया फलाभ्याम फलेभ्यः फल फलत फलन फलात फलाभ्याम और फलात। हाँ। फलेभ्यः फलस्य फलायोः फलानां फले फलायोः फलेषु हे फले हे फलानि करन्त नपुंसक कलिंग वरी शब्दः वरी वरीनि वारी वारी। say again Prabhu वारी। vari vari No, vari not wari. Wari means water. Wari. Is there. yes Prabhu vari varini varini vari varini varini varina varibhyam varibhihi varini varibhyam varibhyaha varinaha varibhyam varibhyaha varinaha varinoho varinam varini varinoho varishu he vari he vari he varini he varini karanta napumsa kalinga de dadi dadi शब्दः Yogurt. dadi Dadi शब्द है। yes Prabhu dadi dadini dadini dadi dadini dadini dadna dadibhyam dadibhihi dadne dadibhyam dadibhyaha dadnaha dadibhyam dadibhyaha dadnaha dadnoho dadnam dadina dadini dadnoho dadishu he dadi he dadi he dadini he dadini ukaranta napumsa kalinga मधु शब्दः मधु मधुनि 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 मधु मधुनि मधुनि मधुना मधुभ्यम मधुभिहि मधुने मधुभ्यम मधुभ्यः मधुनः मधुभ्यम मधुभ्यः मधुनः मधुनोः मधुनाम मधुनि मधुनोः
मधुषु हे मदोहो मदो हे मधु हे मधुनी हे मधुनी उकारांत पुल्लिंग सर्वनाम सर्व शब्दः अकारांतः पुल्लिंग यस प्रभु हम्म, सर्व सर्व सर्वौ सर्वे सर्वम सर्वौ सर्वन सर्वना सर्वेण सर्वम हम्म, सर्वे sorry प्रभु सर्वेना सर्वभ्यम सर्वैः सर्वश वस में सर्वभ्यम सर्वेभ्यः सर्वस्मत् सर्वस्मद् सर्वस्मात् सर्व सर्वस्मत् and सर्वस्मद् दी प्रभु हम्म, सर्वभ्यम सर्वेभ्यः सर्वस्य सर्वयोः सर्वेषां सर्वस्मिन् सर्वयोः सर्वेषु अकरंत पुल्लिंग सर्वनाम पूर्व शब्दः पूर्वा पूर्वौ पूर्वे पूर्वः पूर्वं पूर्वौ पूर्वन् पूर्वेना पूर्वाभ्याम पूर्वहि पूर्वस्मै पूर्वाभ्याम पूर्वाभ्यः पूर्वस्मत् पूर्वस्मद् पूर्वा पूर्वद् पूर्वाभ्याम पूर्वेभ्यः पूर्वस्य पूर्वयोः पूर्वेषां पूर्वस्मिन् पूर्वे पूर्वयोः पूर्वेषु अकारांत श्रीलिंग सर्वनाम सर्व शब्दः this is सर्व feminine gender sarva. Sarva means all. यस प्रभु सर्वा सर्वे सर्वः सर्वं सर्वे सर्वः सर्वया सर्वभ्यं सर्वभिः सर्वस्यै सर्वभ्यं सर्वभ्यः सर्वस्यः सर्वभ्यं सर्वभ्यः सर्वस्यः सर्वयोः सर्वसं सर्वस्यं सर्वयोः सर्वसु मकरंत पुल्लिंग सर्वनाम किम शब्दः खा खौ कि खम खौ खन किन खाभ्यम केन यस प्रभु केन खाभ्यम इहि कैः कस्मै say again प्रभु कैः कैहि कैहि one more time I repeat that प्रभु कैहि कस्मै खाभ्यम केभ्यः
कस्मत् कस्मद् काभ्यम केभ्यः कस्य कायोः केषां कस्मिन् शाम केषां. Yes, Prabhu. Thank you. कस्मिन् कायोः केषु मकरन्त श्रीलिंग सर्वनाम किम शब्दः का के कः कम के कः कया काभ्याम काभिः कस्यै काभ्याम काभ्यः कस्यः काभ्याम काभ्यः कस्यः कायोः काशं कस्यं कायोः काशु मकरन्त नपुंसकलिंग सर्वनाम किम शब्दः किम के खनी कानी किम कानी किम के कानी केन काभ्याम काहि कैहि कस्मै काभ्याम केभ्यः कस्मत् कस्मद् काभ्याम केभ्यः कस्य कायोः केषां कस्मिन् कायोः केषु मकरन्त पुल्लिंग सर्वनाम इदं शब्दः अयम् इमे मौ इमि इमम् इमौ इमन् अनेन आभ्यम. What is this letter again, Prabhu? एभिः अस्मै आभ्यम एभ्यः अस्मत् अस्मद् आभ्यम एभ्यः अस्य अनायोः एषम् अस्मिन् अनायोः एषु मकरन्त श्रीलिंग सर्वनाम इदं शब्दः इयम् इमि इमः इमम् इमि इमः अनाय आभ्यम आभिः अस्यै आभ्यम आभ्यः अस्यः आभ्यम आभ्यः अस्यः अनायोः अस्तं अस्यम् आसम् अस्यम् अनायोः आशु मकरन्त नपुंसकलिंग सर्वनाम इदं शब्दः इदम् इमे इमानि इदम् इमे इमानि इनेन आभ्यम आभिः एभिः अस्मै आभ्यम एभ्यः
अस्मत्, अस्मद्, अभ्यम, भ्यः, अस्या, अनायोः, शम, अस्मिन्, अनायोः, एषु, दकरन्त पुल्लिंग सर्वनाम, तद शब्दः, सः, तौ, ते, तं, तौ, तं, तेन, ताभ्यां, तहि, तैः, तस्मै, ताभ्यां, तेभ्यः, तस्मत्, तस्मद्, ताभ्यां, तेभ्यः, तस्य, तयोः, तेषां, तस्मिन्, तयोः, तेषु, दकरन्त स्त्रीलिंग सर्वनाम तद शब्दः तेषु तस्मिन् तयोः तासु what yes प्रभु सा ते तः तं ते तः ताया ताभ्यां ताभिः तस्यै ताभ्यां ताभ्यः तस्यः ताभ्यां ताभ्यः तस्यः तयोः तसं शं सं तस्यं तयोः तसु दकरन्त नपुंसक कलिंग सर्वनाम तद शब्दः तत् तद ते तानि तत् तद ते तानि तेना ताभ्यां तहि तैः तैः तस्मै ताभ्यां तेभ्यः तस्मत् तस्मद् ताभ्यां तेभ्यः तस्य तयोः तस्म तस्मन् तस्मिन् sorry प्रभु तस्मिन् तयोः तेषु दकरन्त पुल्लिंग सर्वनाम एतद् शब्दः एषः एषौ एतौ एति एतं एतौ एतन् एतेन एताभ्यां एतहि एतस्मै एताभ्यां एतेभ्यः एतस्मत् एतस्मद् एताभ्यां एतेभ्यः एतस्य एताभ्योः एतेषां एतस्मिन् एतयोः एतेषु दकरन्त स्त्रीलिंग सर्वनाम एतद् शब्दः एषा एते एतः एतं एते एतः एतया एताभ्यां एताभिः एतस्यै एताभ्यां एताभ्यः एतस्यः एताभ्यां एताभ्यः एतस्यः एतयोः एतासां एतस्यां एतयोः एतासु दकरन्त नपुंसक कलिंग
सर्वनाम एतद शब्दः एतद एतत् एतद एते एतानि एतत् एतद एते एतानि एतेन एताभ्याम एतहि एतस्मै एताभ्याम एतेभ्यः एतस्मत् एतस्मद् एताभ्याम एतेभ्यः एतस्य एतायोः एतेषाम् एतस्मिन् एतायोः एतेषु दकारान्त स्त्रीलिंग सर्वनाम अस्मद् शब्दः अहम अवम वयम मम मा अवम अवनौ अस्मत् माम अवाम अस्मान मा नौ नः Yes, Prabhu. Asman, asnaha, asmanaha, maya, avabhyam, asmabhihi, ayam, ayami, avabhyam, now asmabhyam, bhyam, mad, avabhyam, asmad, mam, me, avayoho, makam, maye. Say, Prabhu. अस्माकम Asmakam. That's Prabhu. Maye. No, it's not it's asmakam. It's not asmakam. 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 That's Prabhu. Maye. Avayoho. Asmasu. Dakaranta. Srilinga. Sarvanam. Yushman. Shabdaha. Yuvam. Yam. Tivam. Tiva. Yuvam. Tvam. Yuvam. Yuyam. Yuvam. Yushman. Tvam. Tivaya. Yuvam. Yushman. Twa. Vam. Vah. Options. Yes, Prabhu. Tvaya. Yuvabhyam. Yushmabhihi. Tubhyam. Yuvabhyam. Yushmabhyam. Te. Vam. Vah. Somewhere you will see te, or you will see vam, or you will see vah. That means is equal to tubhyam, yuvabhyam, yushmabhyam. Chaturthi vibhakti. Twat, Yes, Prabhu. yuvabhyam, yushmad. These are the two
words asmad and yushmad, these are used very much. I and you, and this last one bhavat shabda. So that's why asmad and yushmad has many options, because everywhere you will not see this form. You will see ma, no, naha, or twa, vaha, like that. Prabhu, I can ask a question? Yes. So even though the option, the meaning remain the same? Yes, when there is an option, you can use any one. Okay. So in the scriptures, mostly the short form is used. They use the short form. Okay. So you will see vam, vaha, twa, te, ma, me, no, naha. This you will see a lot out of asmad and yushmad shabda. So then we get confused. That's why he has given here. So tvam, Okay. yuvam, yuyam. Let's study the asmad shabda. Aham, avam, vayam, mam, avam, asman, ma, nau, nah, maya, avabhyam, asmabhi, mahyam, avabhyam, asmabhyam, me, nau, nah, mat, avabhyam, asmat. Here, mat or mad, asmat or asmad. That's it. Yes, Prabhu. आवयोः अस्माकं, मे, नौ, नः, मयि, आवयोः अस्मासु. दकारान्तः स्त्रीलिङ्गः सर्वनाम युष्मत् शब्दः. त्वं, युवां, यूयं, त्वां, युवां, युष्मान्, त्वया, युवाभ्यां, युष्माभिः, तुभ्यं, युवाभ्यां, युष्मभ्यं, त्वत्, युवाभ्यां, युष्मत्, तव, युवयोः, युष्माकं, त्वयि, युवयोः, युष्मासु. तकारान्तः पुल्लिङ्गः सर्वनाम भवत् शब्दः. भवान्, भवन्तौ, भवन्तः, भवन्तं, भवन्तौ, भवतः, भवता, भवद्भ्यां, भवद्भिः, भवते, भवद्भ्यां, भवद्भ्यः, भवतः, भवद्भ्यां, भवद्भ्यः, भवतः, भवतोः, भवतां, भवति, भवतोः, भवत्सु. एवमेव भगवत्, गतवत्, श्रुतवत् इत्यादीनां पुल्लिङ्गानां शब्दानामपि रूपाणि भवन्ति. Prabhu, I can remember now what you say. You say the short forms used mainly in scriptures. And I remember in verses, I see things like me, now, and naha, and all these things. I really see it in verses. Yes, this is used. Ma, no, naha in Dvitiya Vibhakti. Only Dvitiya, Chaturthi and Sashti. That's it. Dvitiya ma, no, naha. Chaturthi me, no, naha. Sashti me, no, naha. So Chaturthi and Sashti is same. How Yes, will you Prabhu. understand which may? You have to understand from the context. Okay. And here also, Dvitiya, Chaturthi and Sashti, Yushmat Sabda, Twa, Vam, Vaha. Chaturthi, Te, Vam, Vaha. Sashti, Te, Vam, Vaha. See, in Dvivachan and Bahuvachan it's same, Vam, Vaha, everywhere. Only in Dvitiya, Twa, and Chaturthi, Sashti, Te. That's it. So, from the context you have to understand. Yes, Prabhu. Jayati te dhikam. Bhavan, bhavanto, bhavantah, bhavantam, bhavanto, bhavatah,
भवता भवद्भ्याम भवद्भिः भवते भवद्भ्याम भवद्भ्यः भवतः भवद्भ्याम भवद्भ्यः. This does not have any exception. भवतः भवतोः भवताम भवति भवतोः भवत्सु. So these two words are very important. Asmat Shabda and Yushmat Shabda. You will need it always. Last three is very important out of Sarvanam. Yes, Prabhu. Everything is used like Etat Shabda, Eshaha, Esha, Etat. See, this is masculine, feminine, and neuter. Yes, Prabhu. 37, 38, and 39. Yes. I remember I see this also in scriptures. Swam, Yeah. Itasya, all these things I see already in verses. Yeah. Once you go through this PDF, you will be able to understand more. Yes, Prabhu. Let's read one dhatu, then we will complete at least the dhatus. Dhatu Rupani Bhu Sattayam. Padho. Prabhu, you want me to say it? Yes. Okay. Lut Lakara. Pratama Purushaha. Eka Vachanam. Bhavati. Dvivachanam. Bhavataha. Bahuvachanam. Bhavanita. Bhavati Bhavatah Bhavanti. Bhavasi Bhavatah Bhavatha. Bhavami Bhavavah Bhavamah. Lot Lakara. Bhavatu Bhavatat Bhavatam Bhavantu. Bhava Bhavatat Bhavatam Bhavata. Bhavani Bhavava Bhavama. Lang Lakara. Abhavat Abhavatam Abhavan. Abhavah Abhavatam Abhavata. Abhavam Abhabava Abhavama. Vidhiling Lakara. Bhavet Bhavetam Bhaveyuhu. Bhavehe Bhavetam Bhaveta. Bhaveyam Bhaveva Bhavema. Lrit Lakara. Bhavishyati Bhavishyatah Bhavishyanti. Bhavishyasi Bhavishyatah Bhavishyatha. Bhavishyami Bhavishyavah Bhavishyamah. Ling Lakara. Abhavishyat Abhavishyatam Abhavishyan. Abhavishyah Abhavishyatam Abhavishyata. Abhavishyam Abhavishyava Abhavishyama. Asabhumi. Asti Staha Santi. Asi Sthaha Stha. Asmi Swaha Sma. Lot Lakara. Astu Stat Stam Santu. Edhi Stat Stam Stah. Asani Asav Asam. Lang Lakara. Asit Astam Asan. Asihi Astam Asta. Asam Aswa Asma. Vidhiling Lakara. Syat Syatam Suhu. Syaha Syatam Syata. Syam Syava Syama. Syam Syava Syama. अस धातोः लृट् लकारस्य लृङ् लकारस्य च रूपाणि भू धातोः रूपाणि इव भवन्ति. So this dhatu as dhatu, the lit lakar and ring lakar will be similar to bhu dhatu. Dukri karane, to do.
You see, dukri, it starts with do. In English, that's why it calls to do. In Sanskrit, it's dukri. Do and ya will go away, only kri will remain. So lat lakaraha, karoti, kurutaha, kurvanti, karoshi, kuruthaha, kurutha, karomi, kurvaha, kurmaha. Lot lakaraha, karotu, kurutat, kurutam, kurvantu, kuru, kurutat, kurutam, kuruta, karavani, karavav, karavama, akarot, akurutam, akurvan, akaroh, akurutam, akuruta, akaravam, akurva, akurma. Vidhiling lakara, kuryat, kuryatam, kuryuhu, kuryaha, kuryatam, kuryata, kuryam, kuryava, kuryama. Lit lakara, karishyati, karishyatah, karishyanti, karishyasi, karishyatah, karishyatha, karishyami, karishyavah, karishyamah. Ling lakara, akarishyat, akarisyatam, akarisyan, akarishyah, akarisyatam, akarishyata, akarishyam, akarisyav, akarishyama. Dudaएं दाने, ददाति, दत्तः, ददति, ददासि, दत्थः, दत्थ, ददामि, दद्वः, दद्मः. लोट लकारः, ददातु, दत्तात्, दत्ताम, ददतु, देहि, दत्तात्, दत्तम, दत्त, ददानि, ददाव, ददाम. लंग लकारः, अददात्, अदत्ताम, अददूः, अददाह, अदत्तम, अदत्त, अददाम, अदद्व, अदद्म. विधिलिंग लकारः, दद्यात्, दद्याताम, दद्युः, दद्याः, दद्यातम, दद्यात, दद्याम, दद्याव, दद्याम. लिट लकारः, दास्यति, दास्यतः, दास्यन्ति, दास्यसि, दास्यथः, दास्यथ, दास्यामि, दास्यावः, दास्यामः. लिंग लकारः, अदास्यत्, अदास्यताम, अदास्यन्, अदास्यः, अदास्यतम, अदास्यत, अदास्यम, अदास्याव, अदास्याम. Okay, so we will conclude it here and meet again tomorrow at the same time. Okay, and you practice till then, Prahlad. जी प्रभु जी. Yeah. So you practice and then tomorrow again we will read. We'll read it for 1 week and then we'll again come back to Bhagavad Gita. So prepare as much you can, especially the dhatus. You also read. That will create the samskara. So later on, when you will get different forms of dhatu, you will be able to understand. Especially the dhatus, like say jna avavodhane, to know. Jna, to know. Janati, janitah, jananti, lat lakarah. Janati, janitah, jananti, janasi, janitah, janitha, janami, janiva, janima, lot lakarah. Janatu, janitat, janitam, janantu, janihi, janitat, janitam, janita, janani, janava, janama. Lang lakarah, ajanat, ajanitam, ajanan, ajanaha, ajanitam, ajanita, ajanam, ajaniv, ajanima. Vidhiling lakarah, janiyat, janiyatam, janiyuh, janiyah, janiyatam, janiyat.
जानीयाम, जानीयाव, जानीयाम। लृट् लकार है। ज्ञास्यति, ज्ञास्यतः, ज्ञास्यन्ति, ज्ञास्यसि, ज्ञास्यथः, ज्ञास्यथ, ज्ञास्यामि, ज्ञास्यावः, ज्ञास्यामः। लृङ् लकार है। अज्ञास्यत्, अज्ञास्यताम्, अज्ञास्यन्, अज्ञास्यः, अज्ञास्यतम्, अज्ञास्यत, अज्ञास्यम्, अज्ञास्याव, अज्ञास्याम। जागृ निद्राक्षय। जागर्ति, जागृतः, जाग्रति, जागर्सि, जागृतः, जागृथ, जागर्मि, जागृवः, जागृमः। लोट लकारः। जागर्तुः, जागर्तु, जागृतात्, जागृताम्, जाग्रतु, जागृहि, जागृतात्, जागृतम्, जागृत, जागराणि, जागराव, जागराम। लङ् लकारः। अजागः, अजागृताम्, अजागरुः, अजागः, अजागृतम्, अजागृत, अजागरम्, अजागृव, अजागृम। विधिलिं लकारः। जागृयात्, जागृयाताम्, जागृयुः, जागृयाः, जागृयातम्, जागृयात, जागृयाम्, जागृयाव, जागृयाम। लृट् लकारः। जागरिष्यति, जागरिष्यतः, जागरिष्यन्ति, जागरिष्यसि, जागरिष्यथः, जागरिष्यथ, जागरिष्यामि, जागरिष्यावः, जागरिष्यामः। लृङ् लकारः। अजागरिष्यत्, अजागरिष्यताम्, अजागरिष्यन्, अजागरिष्यः, अजागरिष्यतम्, अजागरिष्यत, अजागरिष्यम्, अजागरिष्याव, अजागरिष्याम। शक्रि शक्तौ। शक्नोति, शक्नुतः, शक्नुवन्ति, शक्नोषि, शक्नुतः, शक्नुथ, शक्नोमि, शक्नुवः, शक्नुमः। लोट लकारः। शक्नोतु, शक्नुतात्, शक्नुताम्, शक्नुवन्तु, शक्नुहि, शक्नुतात्, शक्नुतम्, शक्नुत, शक्नवानि, शक्नवाव, शक्नवाम। लङ् लकारः। अशक्नोत्, अशक्नुताम्, अशक्नुवन्, अशक्नोः, अशक्नुतम्, अशक्नुत, अशक्नवम्, अशक्नुव, अशक्नुम। विधिलिं लकारः। शक्नुयात्, शक्नुयाताम्, शक्नुयुः, शक्नुयाः, शक्नुयातम्, शक्नुयात, शक्नुयाम्, शक्नुयाव, शक्नुयाम। लृट् लकारः। शक्ष्यति, शक्ष्यतः, शक्ष्यन्ति, शक्ष्यसि, शक्ष्यथः, शक्ष्यथ, शक्ष्यामि, शक्ष्यावः, शक्ष्यामः। लृङ् लकारः। अशक्ष्यत, अशक्ष्यत्, अशक्ष्यताम्, अशक्ष्यन्, अशक्ष्यः, अशक्ष्यतम्, अशक्ष्यत, अशक्ष्यम्, अशक्ष्याव, अशक्ष्याम। वदि अभिवादन स्तुत्योः। वन्दते, वन्देते, वन्दन्ते, वन्दसे, वन्देते, वन्दध्वे, वन्दे, वन्दावहे, वन्दामहे। लोट लकारः। वन्दताम्, वन्देताम्, वन्दन्ताम्, वन्दस्व, वन्देथाम्, वन्दध्वम्, वन्दै, वन्दावहै, वन्दामहै। लङ् लकारः। अवन्दत, अवन्देताम्, अवन्दन्त, अवन्दथाः, अवन्देथाम्, अवन्दध्वम्, अवन्दे, अवन्दावहि, अवन्दामहि। विधिलिं लकारः। वन्देत, वन्देयाताम्, वन्देरन्, वन्देथाः, वन्देयाथाम्, वन्देध्वम्, वन्देय, वन्देवहि, वन्देमहि। लृट् लकारः। वन्दिष्यते, वन्दिष्येते, वन्दिष्यन्ते, वन्दिष्यसे, वन्दिष्येथे, वन्दिष्यध्वे, वन्दिष्ये, वन्दिष्यावहे, वन्दिष्यामहे। लृङ् लकारः। अवन्दिष्यत, अवन्दिष्येताम्, अवन्दिष्यन्त, अवन्दिष्यथाः,
अवन्दिश्येथाम, अवन्दिश्यध्वम, अवन्दिश्ये, अवन्दिश्यावहि, अवन्दिश्यामहि। शिंग स्वप्ने, शेते शयाते शेरते, शेषे शयाते शेध्वे, शये शेवहे शेमहे। लोट लकार शेताम शयाताम शेरताम, शेष्व शयाथाम शेध्वम, शयै शयावहै शयामहै। लंग लकार अशेत अशयाताम अशेरत, अशेथाः अशयाथाम अशेध्वम, अशयी अशेवहि अशेमहि। विधिलिंग लकार शयीत शय्याताम शयीरन, शयीथाः शय्याथाम शयीध्वम, शय्य शयीवहि शयीमहि। लिट लकार शैष्यते शैष्येते शैष्यन्ते, शैष्यसे शैष्येथे शैष्यध्वे, शैष्ये शैष्यावहे शैष्यामहे। लृंग लकार अशैष्यत अशैष्येताम अशैष्यन्त, अशैष्यथाः अशैष्येथाम अशैष्यध्वम, अशैष्ये अशैष्यावहि अशैष्यामहि। How many left? Chinchayane. Oh, there are two only. Chinchayane. Chinoti, Chinutaha, Chinvanti, Latlakaraha. Chinoshi, Chinutha, Chinutha. Chinomi, Chinvaha, Chinuvaha, Chinmaha, Chinumaha. Lot Lakara. Chinotu, Chinutat, Chinutam, Chinvantu. Chinu, Chinutat, Chinutam, Chinuta. Chinavani, Chinavava, Chinavama. लंग लकार अचिनोत अचिनुताम अचिन्वन, अचिनोह अचिनुतम अचिनुत, अचिनवम अचिन्व अचिनुव अचिन्म अचिनुम। विधिलिम लकार चिनुयात चिनुयाताम चिनुयुः, चिनुयाः चिनुयातम चिनुयात, चिनुयाम चिनुयाव चिनुयाम। लृट लकार चेष्यति चेष्यतः चेष्यन्ति, चेष्यसि चेष्यतः चेष्यथ, चेष्यामि चेष्यावः चेष्यामः। लृंग लकार अचेष्यत अचेष्यताम अचेष्यन्, अचेष्यः अचेष्यतम अचेष्यत, अचेष्यम अचेष्याव अचेष्याम। चिंचयने. The same dhatu, but that was parasmaipadi, this is atmanepadi. So this dhatu is ubhaipadi, having both forms. Chinchayane. Chinute, lat lakara. Chinute, chinvate, chinvante. Chinushe, chinvate, chinudhve. Chinve, chinvahe, chinuvahe, chinmahe, chinumahe. Lot lakara. Chinutam, chinvatam, chinvatam. Chinushva, chinvatham, chinudhvam. Chinavai, chinavavahai, chinavamahai. Lang lakara. अचिनुत अचिन्वाताम अचिन्वत, अचिनुथाः अचिन्वाथाम अचिनुध्वम, अचिन्वी अचिन्वहि अचिनुवहि अचिन्महि अचिनुमहि. So in the dhatus you have seen one thing, that bhu dhatu, first one, as dhatu, dukri dhatu, ददाति धातु, दुदाने दाने. These are परस्मैपदी. ज्ञा अवबोधने, जागृ निद्राक्षये. It ends with e. जागर्ति, पठति, ज्ञास्यति. शक्ली गतो शक्नोति is also आत्मनेपदी, परस्मैपदी. From vadi, vadi अभिवादन स्तुत्योः. Here Atmanepadi dhatu started. So vandate, the form changed. Vandate. Shing swapne, below. Shete is Atmanepadi dhatu. Ching chayane, chinoti. Ching chayane is a dhatu which has both forms. So chinoti in the second pit, chinute. So three kinds of dhatus has been mentioned here. Okay. So go ahead and we'll meet again tomorrow. Hare Krishna.
Yes, Prabhu. Thank you very much. Hare Krishna. Hare Krishna.